श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 48 सर्गः। भर्तारं निहतं दृष्ट्वा लक्ष्मणं च महाबलं विललापभृशं सीता करुणं शोककर्षिता। ऊचुर्लक्षणिनो ये मां पुत्रिण्यविधवेति च तेऽद्य सर्वे हते रामे ज्ञानिनोऽनृतवादिनः। यज्वनो महिषीं ये माम् ऊचुः पत्नीं च सत्रिणः तेऽद्य सर्वे हते रामे ज्ञानिनोऽनृतवादिनः। ऊचुः संश्रवणे ये मां द्विजाः कार्तान्तिकाः शुभां तेऽद्य सर्वे हते रामे ज्ञानिनोऽनृतवादिनः। वीरपार्थिवपत्नी त्वं ये धन्येति च मां विदुः तेऽद्य सर्वे हते रामे ज्ञानिनोऽनृतवादिनः। इमानि खलु पद्मानि पादयोर्यैः किल स्त्रियः आधिराज्येऽभिषिच्यन्ते नरेन्द्रैः पतिभिः सह। वैधव्यं यान्ति यैर्नार्यः लक्षणैर्भाग्यदुर्लभाः नात्मनस्तानि पश्यामि पश्यन्ति हतलक्षणा। सत्यनामानि पद्मानि स्त्रीणाम् उक्तानि लक्षणैः तान्यद्य निहते रामे वितथानि भवन्ति मे। केशाः सूक्ष्माः समानीलाः भ्रुवौ चासङ्गते मम वृत्ते चारोमसे जङ्घे दन्ताश्चाविरला मम। शङ्खे नेत्रे करौ पादौ गुल्फावूरू च मे चितौ अनुवृत्तनखाः स्निग्धाः समाश्चाङ्गुलयो मम। स्तनौ चाविरलौ पीनौ ममेमौ मग्नचूचुकौ मग्नाचोत्सङ्गिनीनाभिः पार्श्वोरस्काश्च मे चिताः। मम वर्णो मणिनिभः मृदून्यङ्गरुहाणि च प्रविष्ठितां 12 मामूचुः शुभलक्षणाम्। समग्रयवमच्छिद्रं पाणिपादं च वर्णवत् मन्दस्मितेत्येव च मां कन्यालक्षणिनो द्विजाः। आधिराज्येऽभिषेको मे ब्राह्मणैः पतिना सह कृतान्तकुशलैरुक्तं तत्सर्वं वितथीकृतम्। शोधयित्वा जनस्थानं प्रवृत्तिम् उपलभ्य च तीर्त्वा सागरमक्षोभ्यं भ्रातरौ गोष्पदे हतौ। ननु वारुणमाग्नेयम् ऐन्द्रं वायव्यमेव च अस्त्रं ब्रह्मशिरश्चैव राघवौ प्रत्यपद्यताम्। अदृश्यमानेन रणे मायया वासवोपमौ मम नाथावनाथायाः निहतौ रामलक्ष्मणौ।
न हि दृष्टिपथं प्राप्य राघवस्य रणे रिपुः जीवन् प्रतिनिवर्तेत यद्यपि स्यान्मनोजवः न कालस्यातिभारोऽस्ति कृतान्तश्च सुदुर्जयः यत्र रामः सह भ्रात्रा सेते युधि निपातितः न शोचामि तथा रामं लक्ष्मणं च महाबलं नात्मानं जननीं वापि यथा श्वश्रूं तपस्विनीम् सानुचिन्तयते नित्यं समाप्तव्रतमागतं कदा द्रक्ष्यामि सीतां च लक्ष्मणं च सराघवम् परिदेवयमानां तां राक्षसी त्रिजटाब्रवीत् मा विषादं कृथा देवि भर्तायं तव जीवति कारणानि च वक्ष्यामि महान्ति सदृशानि च यथेमौ जीवतो देवि भ्रातरौ रामलक्ष्मणौ न हि कोपपरीतानि हर्षपर्युत्सुकानि च भवन्ति युधि योधानां मुखानि निहते पतौ इदं विमानं वैदेही पुष्पकं नाम नामतः दिव्यं त्वां धारयेन्नैवं यद्येतौ गतजीवितौ हतवीरप्रधाना हि हतोत्साहानिरुद्यमा सेना भ्रमति संख्येषु हतकर्णेव नौर्जले इयं पुनरसम्भ्रान्ता निरुद्विग्नातरस्विनी सेना रक्षति काकुत्स्थौ मया प्रीत्या निवेदितौ सा त्वं भव सुविस्रब्धा अनुमानैः सुखोदयैः अहतौ पश्य काकुत्स्थौ स्नेहादेतद्ब्रवीमि ते अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन चारित्रसुखशीलत्वात् प्रविष्टासि मनो मम नेमौ शक्यौ रणे जेतुं सेन्द्रैरपि सुरासुरैः तादृशं दर्शनं दृष्ट्वा मया चावेदितं तव इदं च सुमहच्चिह्नं शनैः पश्यस्व मैथिली निस्संज्ञावप्युभावेतौ नैव लक्ष्मीः वियुज्यते प्रायेण गतसत्त्वानां पुरुषाणां गतायुषां दृश्यमानेषु वक्त्रेषु परं भवति वैकृतम् त्यज शोकं च मोहं च दुःखं च जनकात्मजे रामलक्ष्मणयोरर्थे नाद्य शक्यम् अजीवितुम् श्रुत्वा तु वचनं तस्याः सीता सुरसुतोपमा कृताञ्जलिरुवाचेदम् एवमस्त्विति मैथिली विमानं पुष्पकं तत्तु सन्निवर्त्य मनोजवं दीना त्रिजटया सीता
लङ्कामेव प्रवेशिता। ततस्त्रिजटया सार्धं पुष्पकादवरुह्य सा अशोकवनिकामेव राक्षसीभिः प्रवेशिता। प्रविश्य सीता बहुवृक्षषण्डां तां राक्षसेन्द्रस्य विहारभूमिं सम्प्रेक्ष्य सञ्चिन्त्य च राजपुत्रौ परं विषादं समुपाजगाम। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 48 सर्गः।